श्री गुरुभ्यो नमः। स्वागतं सर्वेभ्यः। साहित्यदर्पणे तृतीयपरिच्छेदे रसविषयं पश्यन्तः स्मः। तत्र रसः निर्विकल्पकज्ञानेनापि न ग्राह्यते, सविकल्पकः अपि न, परोक्षोऽपि न, अपरोक्षोऽपि न। एवमित्यादिरीत्या रसस्य विशिष्टत्वं प्रतिपादितमस्ति। तेन किं सिद्ध्यति? रसस्य अलौकिकत्वं सिद्ध्यति। तदिदानीं पश्यामः। तत् कथय कीदृगस्य तत्त्वम् अश्रुत अदृष्टपूर्व निरूपणप्रकारस्य इत्याह। तस्मात् अलौकिकः सत्यं वेद्यः सहृदयैरयम्। तत् तथा कथय नाम किं प्रकारकम्? अश्रुत अदृष्टपूर्व निरूपणप्रकारस्य। अश्रुतपूर्वम् अदृष्टपूर्वं, पूर्वं न श्रुतं, पूर्वं न दृष्टम्। एवं रीत्या अस्य रसस्य नाम विलक्षणस्य तत्त्वं किं स्वरूपम् अस्य इति कथय। तदा उच्यते तस्मात् सहृदयैः अयम् अलौकिकः सत्यं वेद्यः। सहृदयैः कीदृशरसः वेद्यते इत्युक्ते अलौकिकरूपेणैव आस्वाद्यते। तत् किं पुनः प्रमाणं तस्य सद्भावे इत्याह। इदानीम् अलौकिकरूपेण सहृदयैः अनुभूयते इत्युक्तम्। अनुभूयते इत्यत्र किं प्रमाणं? प्रमाणं चर्वणा एव अत्र स्वाभिन्ने विदुषां मतं। रसस्य अस्तित्वे प्रमाणम् अत्र उपस्थापितम्। स्वाभिन्ने अत्र विदुषां चर्वणा एव प्रमाणं मतं। स्वाभिन्ने, स्व अभिन्ने, चर्वणा भिन्ने नाम चर्वणा स्वरूपे इत्यर्थः। चर्वणया तत्तु भिन्नं नास्ति। चर्वणा स्वरूपे अत्र नाम रसस्य सद्भावे विदुषां सहृदयानां चर्वणा नाम आस्वादनमेव प्रमाणम्। ज्ञानवेलायां रसप्रतीतिरेव तस्य अस्तित्वे प्रमाणं भवति। यदि रसप्रतीतिः न भवति तर्हि अनुभवोऽपि न जायते। एवं चर्वणा नाम आस्वादनं वृत्तौ विवृणोति। प्रमाणं चर्वणैवात्र स्वाभिन्ने विदुषां मतम् इत्यत्र चर्वणा इति शब्दः वर्तते। तस्य व्याख्यानं करोति आस्वादनं। चर्वणा नाम आस्वादनं। तच्च स्वादः काव्यार्थसम्भेदात् आत्मानन्दसमुद्भवः इत्युक्तप्रकारम्। कीदृशम् आस्वादनं तत्? आस्वादनमेव चर्वणा, तच्च आस्वादनं काव्यार्थसम्भेदात्, काव्यार्थ अनुशीलनात्, आत्मानन्दसमुद्भवः, आत्मानन्दात् समुद्भवः स एव स्वादः इति यदुक्तमस्ति तत्प्रकारकमेव इत्युक्तलक्षणं वर्तते आस्वादनम्। इदानीं काचित् आशङ्का। ननु यदि रसः न कार्यः तत् कथं महर्षिणा नाम भरतेन विभावानुभावव्यभिचारिसंयोगाद् रसनिष्पत्तिः इति लक्षणं कृतम् इति संशीतिः। यतोहि विभावानुभावव्यभिचारी संयोगात् रसनिष्पत्तिः इति उक्तत्वात् तत्र पञ्चमी वर्तते। तेन विभावानुभावव्यभिचारिसंयोगः कारणं, रसः कार्यम् इति यदि तत्र वक्तव्यं भवति, अत्र उच्यते रसः कार्यः न इति, तर्हि महर्षिणा यदुक्तं विभावानुभावव्यभिचारिसंयोगात् रसनिष्पत्तिः इति एतत्तु समीचीनं न भवति इति वक्तव्यं भवति। तस्य परिहारः कथम्? निष्पत्त्या चर्वणस्यास्य निष्पत्तिरुपचारतः।
चर्वणस्य निष्पत्त्या अस्य नाम रसस्य उपचारतः निष्पत्तिः। चर्वणा नाम तो पूर्वमुक्तं काव्यार्थभावना आस्वादनम् इति। तस्य निष्पत्त्या तत्तु उत्पद्यते खलु, चर्वणा तु उत्पद्यते, अतः तस्य निष्पत्त्या उत्पत्त्या अस्य रसस्यापि उपचारतः अभेदारोपात् गौणरूपेण निष्पत्तिः उत्पत्तिः कथिता वर्तते। वस्तुतः उत्पत्तिः नास्ति, किन्तु उपचारतः एव निष्पत्तिः कथिता। अतः रसस्य कार्यत्वम् इति न वक्तव्यम्। उत्पद्यते निष्पद्यते इत्यनेन तस्य कार्यत्वं वर्तते इति वक्तुं न शक्यते। केवलं चर्वणस्य निष्पत्त्या एव अस्य उपचारतः निष्पत्तिः उक्ता वर्तते। यद्यपि रसाभिन्नतया चर्वणस्यापि न कार्यत्वं, तथापि तस्य कादाचित्कतया उपचरितेन कार्यत्वेन कार्यत्वम् उपचर्यते। यद्यपि रसाभिन्नतया, इदानीम् उक्तं खलु रसरूपतया चर्वणा एव रसरूपः, चर्वणारूपः रसः इत्यादि, तेन आस्वादनस्य रसरूपस्य न कार्यत्वं, रसः कार्यं न इत्युक्तं। तर्हि चर्वणारूपः यदि सः भवति तर्हि चर्वणायाः अपि कार्यत्वं न सङ्गच्छते इति यदि उच्यते तत्तु सत्यमेव, किन्तु तस्य नाम चर्वणस्य कादाचित्कतया उपचरितेन कार्यत्वेन, कादाचित्कं नाम कदाचित् भवति, नाम आविर्भाव तिरोभावः येषां वर्तते तेषां कादाचित्कं, कदाचित् आविर्भवति कदाचित् तिरोभवति इति रीत्या तेन कदाचित् भावेन भावत्वेन उपचरितेन नाम लक्षणया प्रतीतेन गौणरूपतया कार्यत्वं जन्यत्वं चर्वणस्य, अतः कार्यत्वम् उपचर्यते, आरोप्यते कार्यत्वम् इति वक्तव्यं भवति। रसस्य अभिन्नतया रसाभिन्नतया, रसात् तु तद् भिन्नं नास्ति इति हेतोः आस्वादनमपि कार्यमिति वक्तुं न शक्यते। रसः कार्यं चेदेव आस्वादनमपि कार्यमिति वक्तुं शक्यते, यतोहि द्वयमपि अभिन्नं, भिन्नता नास्ति इति हेतोः। किन्तु रसाभिन्नतया आस्वादनमपि न कार्यं यद्यपि, तथापि आस्वादनस्य आविर्भावतिरोभाववशात् कदाचित् भावत्वेन लक्षणया प्रतिपादितेन कार्येण कार्यत्वं च आरोप्यते इति ज्ञेयम्। तेन तस्य कार्यत्वमस्ति इति हेतोः रसस्यापि कार्यत्वम् इति न शङ्कनीयम् इति अस्य अभिप्रायः विश्वनाथस्य। अत्र अवाच्यत्वादिकं तस्य वक्ष्ये व्यञ्जनरूपणे इति वदति। अस्य अवाच्यत्वादिकं तस्य नाम रसस्य अत्र अवाच्यत्वादिकं, रसः वाच्यः न भवति। यद्यपि व्यङ्ग्ये वस्तुव्यङ्ग्यः पुनः अलङ्कारव्यङ्ग्यः रसव्यङ्ग्यः इति अस्ति, तथापि रसस्तु कदापि वाच्यः न भवति। कदाचित् वस्तु अलङ्कारौ वाच्यौ भवतः, परन्तु रसस्तु कदाचिदपि वाच्यः न भवति इति आनन्दवर्धनाचार्येण उक्तमस्ति। तेन एषः अपि वदति यत् अवाच्यत्वादिकं तस्य रसस्य अवाच्यत्वादिकं अवाच्यत्वम् आदि इति शब्देन अलक्ष्यत्वमपि ग्राह्यते। व्यञ्जनरूपणे, व्यञ्जनानिरूपणावसरे वक्ष्ये नाम निरूपयिष्ये। तस्य रसस्य आदिशब्दात् लक्ष्यत्वादि इति वृत्तौ निरूपितमस्ति। इत्यनेन रसः कदापि अभिधाविषयो वा लक्षणाविषयो वा न भवति। ननु यदि मिलिताः रत्यादयः रसाः तत् कथम् अस्य स्वप्रकाशत्वं कथं वा अखण्डत्वम् इति प्रश्नः भवति। मिलिताः रत्यादयः, मिलिताः नाम समुदिताः एकत्रीकृताः
कथम एकत्रीकृताः मिलिताः विभावानुभाव व्यभिचारी भावैः। मिलिताः रत्यादयः रतिप्रभृति स्थायी भावाः। यतोहि विभावानुभाव व्यभिचारिणः स्थायी भावेन सह यदा संयोगं प्राप्नुवन्ति तदा एव रसनिष्पत्तिः इति अस्ति। तेन तादृशाः रत्यादयः विभावानुभाव व्यभिचारिभिः मिलिताः समुदिताः रसाः तत् कथम् अस्य स्वप्रकाशत्वं। रसनिष्पत्तिः इति तु तत्र उक्तमस्ति। स्थायी भावेन यदा संयोगः भवति एतेषां तदा रसनिष्पत्तिर्भवति इति। तर्हि स्वप्रकाशत्वं नाम निजज्ञानज्ञेयत्वं पुनः अखण्डत्वं च कथं भवति इत्यस्य उत्तरम् एवं वदति। रत्यादिज्ञानतादात्म्यादेव यस्माद् रसो भवेत् ततोऽस्य स्वप्रकाशत्वम् अखण्डत्वं च सिद्ध्यति। यस्मात् ज्ञानतादात्म्यात् एव रत्यादिः रसः भवेत् ततः अस्य स्वप्रकाशत्वम् अखण्डत्वं च सिद्ध्यति। यस्मात् नाम यतः ज्ञानतादात्म्यात् काव्यश्रवणादिवेलायां स्वस्वविषयक ज्ञानस्वरूपत्वं पुरस्कृत्य एव विद्यमानः रत्यादिः रसः भवेत्। विभावादि समूहालंबन ज्ञानमेव रसः भवेत्। अतः तस्मादेव हेतोः अस्य नाम रसस्य स्वप्रकाशत्वं सिद्ध्यति, अखण्डत्वं च सिद्धं भवति। यदि रत्यादिकं प्रकाशशरीरात् अतिरिक्तं तर्हि तदैव स्वप्रकाशत्वं न सिद्ध्येत् इति काचित् आशंका वृत्तौ एतत् विवृणोति। यदि रत्यादिकं प्रकाशशरीरात् अतिरिक्तं स्यात् तदा एव अस्य स्वप्रकाशत्वं न सिद्ध्येत् इति। रत्यादिकं नाम रति विभावादि भावसमूहः प्रकाशशरीरात् नाम ज्ञानस्वरूपात् अतिरिक्तं स्यात्, भिन्नं स्यात्, तदा अस्य रसस्य स्वप्रकाशत्वं नाम स्वतः प्रकाशमानत्वं न सिद्ध्येदेव। तथा न, तस्य उत्तरं वदति। तादात्म्याङ्गीकारात् रत्यादिकं प्रकाशशरीरात् अतिरिक्तं न, तादात्म्याङ्गीकारात् रत्यादि तज्ज्ञानयोः ऐक्यस्य अभ्युपगमात्। तथा वक्तुं न शक्यते। नाम तस्य स्वप्रकाशत्वं न सिद्ध्यति इति वक्तुं न शक्यते। कस्मात् कारणात्? तादात्म्याङ्गीकारात्। अत्र प्राचीनानाम् उक्तेः प्रमाणमपि ददाति। यदुक्तं यद्यपि रसानन्यतया चर्वणापि न कार्या तथापि कादाचित्कतया कार्यत्वम् उपकल्प्य तदेकात्मनि अनादिवासनापरिणतिरूपे रत्यादिभावेऽपि व्यवहारः इति भावः। यद्यपि रस अनन्यतया रसादि भिन्नत्वेन चर्वणा आस्वादनमपि न कार्या, कार्यरूपा न भवति, न जन्या, तथापि कादाचित्कतया कदाचित् भवत्वेन कदाचित् भवति इति हेतोः कार्यत्वं तस्य कार्यरूपत्वम् उपकल्प्य आरोप्य तदेकात्मनि चर्वणैकस्वरूपे अनादिवासना परिणतरूपे नाम चिरन्तन संस्कारविशेषस्य परिणामस्वरूपे रत्यादिभावे रत्यादिस्थायी भावेऽपि व्यवहारः लक्षणया विभावादि कार्यत्वेन चर्वणायाः व्यवहारः इति ज्ञेयम्। सुखादि तादात्म्याङ्गीकारे च अस्माकीं सिद्धान्तशय्यामधिशय्य दिव्यं वर्षसहस्रं प्रमोदनिद्रामुपेयाः इति च उक्तं वर्तते।
सुखादि तादात्म्यांगीकारे रसस्य सुखचैतन्य चमत्कारेण अभेदस्वीकारे अस्मदीयां काव्यशास्त्रसम्बन्धिनीं सिद्धान्तशय्यां सिद्धान्तः नाम रसः आनन्दमयः चिन्मयः चमत्कारमयः च इत्थम् एतदेव इयमेव शय्या विश्रामस्थानं भवति अधिशय्या नाम आश्रित्य दिव्यं वर्षसहस्रम् अनन्तकालपर्यन्तमपि प्रमोदनिद्राम् आनन्दनिद्राम् उपेयाः प्राप्नुहि इति च उक्तं वर्तते। एतदपि वाक्यम् अस्य उपस्कारकमस्ति इति विश्वनाथस्य मतम्। अभिन्नोऽपि स प्रमात्रा वासनोपनीत रत्यादि तादात्म्येन गोचरीकृतः इति च उक्तमस्ति। अभिन्नः नाम भेदरहितः अपि सः रसः प्रमाता सामाजिकः तेन वासनोपनीत रत्यादि तादात्म्येन वासनया उपस्थापित रत्यादि अभेदेन गोचरीकृतः नाम विषयीकृतः इत्यपि उक्तम्। ज्ञानस्य स्वप्रकाशत्वम् अनङ्गीकुर्वताम् उपरि वेदान्तिभिरेव पातनीयो दण्डः तादात्म्यादेव अस्य अखण्डत्वम् इति रसस्य अखण्डत्वमनेन समर्थितमस्ति। ज्ञानस्य स्वप्रकाशत्वं ये न अङ्गीकुर्वन्ति अनङ्गीकुर्वताम् नैयायिकाः अत्र उद्दिष्टाः। ज्ञानस्य अनुव्यवसायेनैव ग्रहः तेषां मते ज्ञानरूपस्य रसस्य स्वप्रकाशत्वं ते न अङ्गीकुर्वन्ति। तेषाम् उपरि वेदान्तिभिः एव दण्डः पातनीयः। अद्वैतिनः ज्ञानस्य स्वप्रकाशत्वं समर्थयन्ति, तेन तैः एव एते दण्डनीयाः। उत्तरं तैः एव दातव्यमिति पर्यवसितः अर्थः। अस्य रसस्य तादात्म्यात् ज्ञानस्य अभेदादेव अखण्डत्वं सिद्ध्यति। रत्यादयो हि प्रथमम् एकैकशः प्रतीयमानाः सर्वेपि एकीभूताः स्फुरन्त एव रसताम् आपद्यन्ते। रत्यादयः नाम रत्यादिभावाः प्रथमं प्राक् एकैकशः एव एकैकत्वेन प्रतीयमानाः ज्ञायमानाः पृथगेव ज्ञायन्ते प्रथमतया। सर्वेपि तदनन्तरम् एकीभूताः एकरूपतामापन्नाः स्फुरन्तः नाम चिद्भावं प्राप्नुवन्तः रसताम् आपद्यन्ते रसभावतां प्राप्नुवन्ति। तदुक्तं तत्र प्राचीनसम्मतिमपि दर्शयति विश्वनाथः। विभावा अनुभावाश्च सात्विका व्यभिचारिणः प्रतीयमानः प्रथमं खण्डशो यान्त्यखण्डताम्। विभावाः अनुभावाः सात्विकाः व्यभिचारिणश्च भावाः प्रथमं खण्डशः नाम भिन्नभिन्नरूपेण प्रतीयमानाः सन्तः ज्ञायमानाः अखण्डतां व्यञ्जनया एकरूपतां यान्ति एकरूपतां प्राप्नुवन्ति। परमार्थतस्तु अखण्ड एव अयं वेदान्तप्रसिद्ध ब्रह्मतत्त्ववद् वेदितव्यः। परमार्थतः वस्तुतः अन्तिमरूपेण अखण्डः एव अयं वेदान्तप्रसिद्ध ब्रह्मतत्त्ववत् वेदान्ते प्रसिद्धं यत् ब्रह्मतत्त्वं वर्तते तद्वत् ज्ञातव्यः। इदानीं विभावस्वरूपनिरूपणाय उपक्रमते। एतावत्पर्यन्तमपि विभावानुभावव्यभिचारिसंयोगाद् रसनिष्पत्तिः इत्यस्य रससूत्रस्य विवरणं कृतम्। इदानीम् एकैकशः विभावो नाम कः अनुभावो नाम कः इत्यादि विवृणोति। के ते विभावानुभावव्यभिचारिणः इत्यपेक्षायां विभावम् आह। रत्याद्युद्बोधका लोके विभावाः काव्यनाट्ययोः। लोके रत्यादि उद्बोधकाः नाम स्थायिनाम् उद्बोधकाः काव्यनाट्ययोः विभावाः। लोके जगति
रत्यादि उद्बोधकाः रति प्रभृति भावानाम् आविर्भावकाः ये भवन्ति ते एव काव्यनाट्ययोः विभावाः इति कथ्यन्ते। ये लोके रति हास क्रोध इत्यादि उद्बोधनकर्तारः ते काव्ये नाट्ये विभावपदेन कथ्यन्ते। लोके यत् कारणमित्युच्यते कार्यमित्युच्यते सहकारी इत्युच्यते ते एव विभावानुभाव व्यभिचारी इत्यादि शब्देन काव्ये व्यवह्रियन्ते। ये हि लोके रामादिगत रतिहासादीनाम् उद्बोधकारणानि सीतादयः ते एव काव्ये नाट्ये च निवेशिताः सन्तः विभाव्यन्ते आस्वादाङ्कुर प्रादुर्भावयोग्याः क्रियन्ते सामाजिक रत्यादिभावाः एभिः इति विभावाः इत्युच्यन्ते। लोके नाम लोकव्यवहारे रामादिगत रतिहासादीनां रामादिगतं नाम रामादिसम्बन्धात् रामादिसम्बन्धितः इति रतिहास शोकादीनाम् उद्बोधकारणानि उद्बोधनहेतवः सीतादयः भवन्ति। ते एव काव्ये नाट्ये च निवेशिताः नाम गृहीताः सन्तः विभाव्यन्ते। विभाव्यन्ते इत्यस्य कोऽर्थः आस्वादाङ्कुर प्रादुर्भावयोग्याः भवन्ति क्रियन्ते आस्वाद प्ररोहण प्रकटनार्हाः क्रियन्ते सामाजिक रत्यादिभावाः एभिः इति व्युत्पत्त्या विभावाः इत्युच्यन्ते। भर्तृहरिणा एवमुक्तम् शब्दोपहितरूपांस्तान् बुद्धेर्विषयतां गतान् प्रत्यक्षानिव कंसादीन् साधनत्वेन मन्यते। शब्दोपहितरूपान् बुद्धेः विषयतां गतान् तान् प्रत्यक्षान् कंसादीन् इव साधनत्वेन मन्यते इति अन्वयः। शब्दोपहितरूपान् शब्दैः नाम काव्यान्तर्गतपदैः उपहितानि उपस्थापितानि रूपाणि रूपाणि नाम स्वभावाः येषां तान् अतएव बुद्धेः विषयतां गतान् गोचरतां प्राप्तान् प्रत्यक्षान् कंसादीन् इव साधनत्वेन नाम वीररसोद्बोधन साधनत्वेन मन्यते। तद्भेदौ आह विभावस्य भेदौ द्वौ आलम्बनोद्दीपनाख्यौ तस्य भेदा उभौ स्मृतौ। तस्य नाम विभावस्य आलम्बनोद्दीपनाख्यौ आलम्बन विभावः उद्दीपन विभावः इति द्वयम् उभौ द्वौ भेदौ प्रकारौ स्मृतौ कथितौ वर्तेते। आलम्बनोद्दीपन भेदेन विभावः द्विधा भवति। तत्र आलम्बन विभावो नाम कः? आलम्बनं नायकादिः तमालम्ब्य रसोद्गमात्। नायकादिः आलम्बनं किमर्थं? तम् आलम्ब्य रसोद्गमात्। नायकादिः इत्युक्ते नायकः नायिका च आलम्बनं भवति। कारणं किम् इत्युक्ते नायकादिकम् आलम्ब्यैव आधारीकृत्यैव रसप्रादुर्भावः भवति। यम् अवलम्ब्य रसप्रादुर्भावः सः आलम्बनमिति उच्यते। वृत्तौ विवृणोति आदिशब्दात् नायिका प्रतिनायिकादयः। अत्र यस्य रसस्य यः विभावः सः तत्स्वरूपवर्णने वक्ष्यते इति। आदिशब्दात् नायकादि इति पदे आदिशब्दात् नायिका प्रतिनायिकादयः गृह्यन्ते। अत्र नाम अस्मिन् प्रकरणे यस्य रसस्य यः विभावः सः विभावः तत्स्वरूपवर्णने तस्य विभावस्य स्वरूपवर्णने रसस्य स्वरूपं यत्र वर्ण्यते तत्र अस्माभिः वक्ष्यते। इतः परं
नायकस्य लक्षणं वदति। त्यागी, कृति, कुलीनः, सुश्रीकः, रूपयौवनोत्साही, दक्षः, अनुरक्तलोकः, तेजो वैदग्ध्यशीलवान् नेता, एतादृशः नायकः भवति। त्यागी नाम दानशीलः, कृति कुशलः, कुलीनः नाम उच्चकुले प्राप्तजन्म, सुश्रीकः संपत्त्या युक्तः, रूपयौवनोत्साही सौंदर्य तारुण्य उत्साहैः संपन्नः, दक्षः निपुणः नाम क्षिप्रकारी, अनुरक्तलोकः नाम लोकः यस्मिन् अनुरज्यते, अनुरागयुक्तजनः जनाः अस्मिन् अनुरागं प्रकटयन्ति इति। तेजो वैदग्ध्यशीलवान्, तेजः नाम परकृतनिन्दासहिष्णुता, वैदग्ध्यं नाम नैपुण्यं, शीलं सद्वृत्तं तद्वान् एतैः विशिष्टः, एतादृशगुणविशिष्टः नेता नाम नायकः भवति। दक्षः क्षिप्रकारी शीलं सद्वृत्तम् एतत्तु वृत्तौ विवृणोति। एतत् सर्वम् एवमादिगुणसम्पन्नः नेता नायकः भवति। नायकस्य भेदान् वदति। धीरोदात्तः, धीरोद्धतः तथा धीरललितश्च, धीरप्रशान्त इत्ययम् उक्तः प्रथमश्चतुर्भेदः। धीरोदात्तः धीरः उदात्तश्च, धैर्ययुक्तः सन् उन्नतस्वभावः भवति। अभिज्ञानशाकुन्तले दुष्यन्तः धीरोदात्त नायकः वर्तते। द्वितीयः धीरोद्धतः, धीरः उद्धतश्च, उद्धतः नाम अविनीतस्वभावः। वेणीसंहारनाटके भीमः तादृशः नायकः। धीरललितः, धीरः सन् ललितः कोमलस्वभावः। स्वप्नवासवदत्तनाटके उदयनः तथा भवति। धीरप्रशान्तः, धीरः सन् प्रशान्तः विनीतस्वभावः यः भवति, नागानन्दे जीमूतवाहन इव, स एव उदाहरणं भवति अस्य। एतेषु प्रथमः नाम धीरोदात्तः। तत्र चतुर्विधः भवति। एवं चतुर्विधः भवति नायकः। तत्र धीरोदात्तस्य एवं लक्षणम्: अविकत्थनः, क्षमावान्, अतिगम्भीरो महासत्वः, स्थेयान् निगूढमानो, धीरोदात्तो दृढव्रतः कथितः। अविकत्थनः, क्षमावान्, अतिगम्भीरः, महासत्वः, स्थेयान् निगूढभावः, दृढव्रतः नायकः, धीरोदात्तः कथितः इति कारिकायाः अन्वयः। अविकत्थनः इत्युक्ते यः आत्मश्लाघनं न करोति, अनात्मश्लाघी। पुनः क्षमावान्, क्षमाशीलः। अतिगम्भीरः नाम दुर्बोधाभिप्रायः। अस्य मनसि कः विचारः वर्तते, कः अभिप्रायः वर्तते इति यः कोऽपि ज्ञातुं न शक्नोति, तादृशः भवति अतिगम्भीरः। महासत्वः हर्षशोकादिभिः अनुद्वेलितचित्तः, नाम हर्षः भवतु शोकः वा भवतु, तस्य सत्वं नाम बलं, मनोबलं न कम्पते, महासत्वः इति उच्यते। अत एव स्थेया, स्थिरप्रकृतिः। निगूढभावः, यद्यपि मानम् इत्यादि अस्ति तस्य मनसि, तथापि तादृशगुणान् तिरोहितान् करोति, न प्रकटयति लोकानां पुरतः, तेन निगूढभावः इत्युक्तम्। दृढव्रतः नाम सत्यप्रतिष्ठः। एतादृशः नायकः
धीरोदात्तः कथितः। अविकत्थनो अनात्मश्लाघाकरः इति वृत्तौ केषाञ्चन शब्दानां विवरणं करोति। महासत्वः हर्षशोकादि अनभिभूतस्वभावः। सामान्यमनुष्यः तु अभिभूतः भवति हर्षशोकादिभिः, परन्तु एषः तथा न। निगूढमानः विनयच्छन्नगर्वः, नाम गर्वः मनसि वर्तते चेदपि विनयं प्रदर्शयति। विनयेन प्रच्छन्नगर्वः। दृढव्रतः अङ्गीकृतनिर्वाहकः। यद् अङ्गीकृतमस्ति, यत् करणीयमस्ति तत् अन्यूनतया क्रियते। रामः, युधिष्ठिरः इत्यादयः अपि धीरोदात्तनायकाः भवन्ति। द्वितीयः धीरोद्धतः। अस्य लक्षणम् एवं भवति। मायापरः, प्रचण्डः, चपलः, अहङ्कारदर्पभूयिष्ठः, आत्मश्लाघानिरतः, धीरैः धीरोद्धतः कथितः। मायापरः, प्रचण्डः, चपलः, अहङ्कारदर्पभूयिष्ठः, आत्मश्लाघानिरतः, धीरैः धीरोद्धतः, धीरोद्धत इति कथितः इति अन्वयः करणीयः। मायापरः, मायापरः इत्युक्ते माया इत्यस्य परप्रतारणा इत्यर्थः, वञ्चनादिक। तस्यां परः नाम आसक्तः, तादृशकार्याणि कर्तुं स्वभावः तस्य वर्तते। पुनः प्रचण्डः, उग्रस्वभावः भवति। चपलः नाम अस्थिरप्रकृतिः, स्थिरता नास्ति। अस्मिन् क्षणे एकरीत्या भवति, अग्रिमक्षणे अन्यरीत्या एव वदति। अहङ्कारदर्पभूयिष्ठः, अहङ्कारः नाम गर्वः, दर्पश्च। तौ भूयिष्ठौ, बहुलौ, यस्य सः अहङ्कारदर्पभूयिष्ठः। आत्मश्लाघानिरतः, आत्मविकत्थनपरः भवति। आत्मानं स्वम् एव प्रशंसति, निजप्रशंसाकरणासक्तः वर्तते। एवं प्रकृतिकः पुरुषः धीरैः नाम विद्वद्भिः धीरोद्धतः इत्युक्तः। धीरश्च सन् उद्धतः भवति इत्युक्तः। वेणीसंहारनाटके भीमसेनः एतादृशः नायकः भवति। वस्तुतस्तु मायापरत्वं धीरोद्धतलक्षणं न भवति वस्तुतः। तथाविधत्वं तु वालिवधे रामस्य, पुनः द्रोणवधे युधिष्ठिरस्यापि तादृशस्वभावः दृश्यते। तादृशं कार्यं कृतं तैः। तेन स्वाभाविकदर्पाहङ्कारभूयिष्ठत्वमेव धीरोद्धतत्वमिति ज्ञेयं। सन्दर्भवशात् अनन्यगतिकतया तथा यदि अनुस्रियते तर्हि धीरोद्धतः भवति इति न। तथा चिन्तिते सति रामः अपि धीरोद्धतः स्यात्, युधिष्ठिरोऽपि धीरोद्धतः स्यात्। अतः शाश्वतरूपेण नाम स्वभावे एव तथा यदि वर्तते तर्हि एव धीरोद्धतः इति ज्ञेयम्। मुद्राराक्षस इत्यादौ मलयकेतोः अपि प्रतिनायकत्वम्। अग्रे धीरललितः, निश्चिन्तः, मृदुः, मृदु, अनिशं, कलापरः धीरललितः स्यात्। मृदुः अनिशं, सदापि मृदुः भवति। निश्चिन्तः नाम निरुद्वेगचित्तः, कदापि तस्य मनः उद्वेगयुक्तं न भवति। मृदुस्वभावः भवति, कोमलस्वभावः। अनिशं कलापरः भवति, तस्य आसक्तिरेव तत्र भवति इति हेतोः निरन्तरं नृत्यगीतादिपरायणः भवति, सः धीरललितः इति उच्यते। वृत्तौ तस्य विवरणमेवं करोति। कला नृत्यादिका, यथा रत्नावल्यादौ वत्सराजादिः, नृत्यं गीतम् इत्यादि, वाद्यम् इत्यादिषु प्रावीण्यं भवति, पुनः आसक्तिरपि भवति।
रत्नावली इत्यादौ वत्सराजः इत्यादयः एतादृशनायकाः भवन्ति। सः ते कीदृशाः भवन्ति राजानः इत्युक्ते सचिवायत्तसिद्धिः, सचिवाः एव तेषां सिद्धौ प्रयत्नादिकं कुर्वन्ति, ते एव साधनानि भवन्ति एतेषाम्। अग्रे धीरप्रशान्तः, सामान्यगुणैर्भूयान् द्विजादिको धीरशान्तः स्यात्। सामान्यगुणैः भूयान् द्विजादिकः नायकः धीरप्रशान्तः इति उच्यते। सामान्यगुणैः, सामान्यगुणाः अत्र त्यागित्वम् इत्यादि नायकसाधारणगुणाः। यतोहि नायकः स एव भवितुमर्हति यः सन्दर्भे आगते सति आश्रितानां कृते त्यागं करोति। अत एव त्यागित्वं तु नायकस्य सामान्यगुणः इति परिगण्यते। त्यागित्वादि नायकसाधारणगुणैः परिपूर्णः अयं भूयान्। द्विजादिकः ब्राह्मणप्रभृतिः नायकः धीरप्रशान्तः भवति। त्यागित्वं कृतित्वम् इत्यादि नायकसामान्यगुणाः तैर्युक्ताः विप्रादिः ब्राह्मणादिः नायकः धीरप्रशान्तः। मालतीमाधवनाटके माधवः एतादृशनायकः भवति। मृच्छकटिके चारुदत्तः। येषां च शृङ्गारीरूपत्वे भेदान् आह। शृङ्गारीनायकानां भेदात् एतत् निरूपयति। येषां चतुर्विधनायकानाम् इत्यर्थः। धीरोदात्त, धीरोद्धत, धीरशान्त, धीरललित एतेषां नायकानाम्। एभिर्दक्षिणधृष्टानुकूलशठरूपिभिस्तु षोडशधा। चतुर्विधनायकानां शृङ्गारीरूपत्वे, शृङ्गारीनायकत्वे भेदान्। दक्षिणधृष्टानुकूलशठरूपिभिः तु षोडशधा। धीरोदात्तादिभिः प्रत्येकमेव दक्षिण धृष्ट अनुकूल शठरूपिभिः। दक्षिणश्च धृष्टश्च अनुकूलश्च शठश्च तद्रूपिभिः नाम तद्रूपयुक्तैः सद्भिः समुदायेन षोडशधा, षोडशप्रकाराः भवन्ति। तत्र तेषां धीरोदात्तादीनां प्रत्येकं दक्षिण धृष्टानुकूलशठत्वेन षोडशप्रकारो नायकः इति वृत्तौ विवृणोति। एषु तु अनेक महिला समरागः दक्षिणः कथितः। तत्र दक्षिणनायकः कीदृशः भवति? अनेक महिलासु समरागः तु दक्षिणः कथितः। अनेक महिलासु एकाधिक नायिकासु समरागः तुल्यानुरागः दक्षिणनायकः इति उच्यते। द्वयोः त्रिचतुः प्रभृतिषु नायिकासु तुल्यानुरागः इति वृत्तौ वर्तते। सः दक्षिणनायकः। यथा स्नाता तिष्ठति कुन्तलेश्वरसुता वारोङ्गराजस्वसुः द्यूतैरात्रिरियं जिता कमलया देवी प्रसाद्याद्य च इत्यन्तःपुरसुन्दरीः प्रतिमया विज्ञाय विज्ञापिते देवे नाप्रतिपत्तिमूढमनसा द्वित्रा स्थितं नाडिकाः। नाम द्वयोः नाम चतुःप्रभृतिषु नायिकासु नाम द्वयोः नायिकयोः अथवा अधिकासु नायिकासु समस्नेहः यस्य भवति तस्य एतद् उदाहरणं भवति। कुन्तलेश्वरसुता स्नाता तिष्ठति, अङ्गराजस्वसुः वारः द्यूते, कमलया इयं रात्रिः जिता, अद्य देवी प्रसाद्या वर्तते इति विज्ञाय अन्तःपुरसुन्दरीः प्रति मया विज्ञापिते अप्रतिपत्तिमूढमनसा देवेन द्वित्राः नाडिकाः स्थितम् इति। सखीं प्रति राज्ञः दाक्षिण्यं विवक्षन्त्या कस्याश्चित् प्रतिहार्याः इयम् उक्तिः।
एवं कृतागा अपि निःशङ्कः तर्जितोऽपि न लज्जितः द्रष्टदोषोऽपि मिथ्यावाक् कथितः द्रष्टनायकः द्वितीयः नायकः। कृतागाः अपि निःशङ्कः भवति, तर्जितः अपि लज्जितः न भवति, द्रष्टदोषः अपि मिथ्यावान्, एतादृशनायकः द्रष्टनायकः इति उच्यते। तेन दोषः क्रियते, अपराधः क्रियते चेदपि सः शङ्कारहितः भवति। नाम मया अपराधः कृतः इति तेन शङ्कापि नानुभूयते, किं भवेत् अग्रे इति शङ्का एव नास्ति, न भवति तस्य। पुनः तर्जितः अपि न लज्जितः, निर्भर्त्सितः अपि। भर्त्सनं कृतं चेत् सामान्यः कश्चन साधारणः मनुष्यः लज्जितः भवति, किन्तु एषः लज्जितः अपि न भवति। द्रष्टदोषः, स्वस्य दोषः तेनैव दृष्टः, विलोकितः चेदपि मिथ्यावाक्, असत्यमेव वदति, मया न कृतम् अथवा मया अपराधः न कृतः, दोषः नाचरितः इत्येव वदति। एतादृशः नायकः द्रष्टनायकः इति कथितः वर्तते। उदाहरणमेवं भवति, शोणं वीक्ष्य मुखं विचुम्बितुमहं यातः समीपं ततः पादेन प्रहृतं तया सपदितं धृत्वा सहासे मयि किञ्चित् तत्र विधातुमक्षमतया बाष्पं सृजन्त्या सखे ध्यातश्चेतसि कौतुकं वितनुते कोपोऽपि वामभ्रुवः। अत्र वस्तुतः निजापराधेनैव शोणमुखं तदेव च चुम्बितुं तदन्तिकगमनात् निःशङ्कत्वेन अस्मिन्नायके इति प्रथमलक्षणसङ्गति। एवञ्च पादप्रहारेण अपमाने सत्यपि तद्वारणेन लज्जायाः अभावात् द्वितीयलक्षणमपि सङ्गच्छते। एवं तृतीयलक्षणस्य उदाहरणं अत्र न दर्शितम्। मालविकाग्निमित्रे इदं पद्यं तस्य लक्षणं भवति। अलमन्यथा गृहीत्वा न खलु मनस्विनी मया प्रयुक्तमिदं। प्रायः समानविद्या परस्परयशः पुरोभागाः इति। अत्र स्वभावतस्तु अग्निमित्रस्य दक्षिणनायकत्वं, तथापि मालविकासक्तिरूपे दोषे महिष्या द्रष्टेपि ईदृशमिथ्यावचनात् तदवसरे तु दृष्टत्वमेव इति केचन वदन्ति। अत्र अग्रे अनुकूलनायकस्य लक्षणम्। अनुकूल एकनिरतः, एकस्यामेव नायिकायाम् आसक्तः अनुकूलनायकः। यथा अस्माकं सखी वाससी न रुचिरे ग्रैवेयकं नोज्ज्वलं नो वक्रा गतिरुद्धतं न हसितं नैवास्ति कश्चिन्मदः किन्त्वन्येऽपि जना वदन्ति सुभगोऽप्यस्याः प्रियो नान्यतः दृष्टिं निक्षिपतीति विश्वमियता मन्यामहे दुस्थितम्। अस्माकं वाससी, हे सखी, तामुद्दिश्य वदति। वसने नाम उत्तरीय अधरीय रूपे न, मनोज्ञे न। अस्माकं ग्रैवेयकं नाम कंठभूषणम्। उज्ज्वलं न, उज्ज्वलं नाम अतिविशदम् इत्यर्थः। अस्माकं गतिः गमनं वक्रा नास्ति, कुटिलता नास्ति गतौ। अस्माकं हसितं न उद्धतं, कश्चित् मदः नाम यौवनगर्वः नास्ति अस्माकं। किन्तु परन्तु अन्येपि जनाः नाम युवतिजनाः कथयन्ति यत् सुभगः अपि अस्याः प्रियः अन्यतः दृष्टिं न निक्षिपति। नाम अस्याः नाम मम कान्तः अन्यस्यां महिलायां विलोकनं नाम दृष्टिं न निक्षिपति, न विन्यस्यति इति हेतोः एतावता विश्वं जगत् दुस्थितं, दुःखेन स्थितं
मन्यामहे इति भावयामहे जानीमहे। अत्र नायकस्य एकस्यामेव नायिकायां निरतत्वात् अनुकूलनायकत्वं तस्य संगच्छते। अग्रे शठनायकं लक्षयति, तद्वयम् अग्रिमपाठे पश्यामः। सर्वेभ्योऽपि धन्यवादाः।